श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणनां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पतान् शृण्वन्नोतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाचिनीवती धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यश्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावाणस्य महिमा अथोऽध्यायाहुश्च पूरुषः आदोऽस्य विश्वाभूतानि कृपाधस्यामृतं दिवि कृपाधूर्तोदयेत् पुरुषः आदोऽस्य हेहाद्भवात् पुनः तथो विश्वं नक्रामत् शासनानशनेऽभि अस्मात् विराड जायत विराजो अधिपूरुषः सजातो अत्यरिश्चत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वतः वसन्तो अस्यासीधाज्यम् ग्रीष्महित्मत्सरद्धभिः सप्तास्यासन् परितयः त्रिसप्तक्षमिदः कृताः देवायत्यघ्यन्तन्वानाः अभद्रन् पुरुषं वशं तं यज्ञं बर्हिषे प्रौक्षण् पुरुषं ध्यातमकृतः तेन देवा अयजन्ता साध्यार्षयश्च ये तस्मादिज्ञात् सर्वहुतः सम्प्रदं प्रहृदाध्यम् अशोकस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादिज्ञात् सर्वहुतः यशस्सामानि जग्धुरे छन्दागुंसि जग्धुरे तस्माद् यजुस्तस्मानजायत तस्मादश्वा अजायन्त एकेशो भयाततः गावोह जग्धुरे तस्माद् तस्माद्ध्याता अजावयः यत्पुरुषं ददतुः हरिताभ्यकल्पयन् मुखं किमस्य कौ बाहु का ऊरुबाधा उच्छयते ब्राह्मणो मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य हत्वैश्च अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत आभ्यामासिदन्तरिक्षं शेष्णोऽध्यौ समवर्तत अभ्यां भूमिर्दधस्तोत्राद् तथा लोकागुम् कल्पयन् एताहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा बिबधनि यदास्ते दाता पुरस्तात् तमुदा जहारा शक्रप्रविद्वान् प्रतिशतस्रजः तमेवं विद्वान्नमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयसन्त देवाः तानि धर्माणि प्रथमान्यासन् लेहनाकं महिमानि सचन्ते यत्र पूर्वे साध्या सन्ति देवाः ओम नमो नारायणाय ओम अभ्यः सम्भूत पृथिव्यैरस आक्ष विश्वकर्मणः समवर्ततादि तस्य त्वष्टाभितद्रूपमेदि तत्पुरुषस्य विश्ववाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णस्तमसः परस्तात् तमेवं विद्वान्नमृत इह भवति अन्यः पन्था विद्यते जनाय प्रजापतिश्चर्तिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः दपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः
देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनुष्याणाम् अमुं मनुष्याणाम् सर्वं मनुष्याणाम् तच्छय्यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवीर्भक्तिरस्तुनः अस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् अण्णोऽस्तु ध्रुपद पञ्चतुष्पद ॐ शान्तिः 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 सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषत्तद्विश्वमुपजीवति अतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महात्मेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते विवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविकुं समुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रतीकात्मकं हृदयं चाप्यतोमुखम् अधो निश्चापितस्यान्तनाभ्यामुपरितिष्ठते बालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्थुलं भक्त्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चर्विश्वतोमुखः सोऽघ्रमुग्विवचन् तिष्ठन्नाहारमधिरकविः धिर्यगोर्धुमदश्यायीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतनमस्तकः तस्य मध्ये वह्निशिखा अणीयो ऊर्ध्वा व्यवस्थितः नीलतोयदमध्यस्था विद्धुल्लेखे भवाश्वरः नीवारशोकवत्तन्वे भीताभास्वत्रिणोपमा तस्याः शिखाया मध्ये परम आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र प्रोक्षर परमेश्वराड ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः मातङ्गवदना आनन्द सदना मातङ्गवदना आनन्द सदना मातङ्गवदना आनन्द सदना मातङ्गवदना आनन्द सदना महादेव शिव शम्भो नन्दन महादेव शिव शम्भो नन्दन आतङ्गवदना आनन्द सदना आतङ्गवदना आनन्द सदना आय विनाशक मूषिकवाहन आय विनाशक मूषिकवाहन माता महेश्वरी भवानी नन्दन माता महेश्वरी भवानी नन्दन महागणपते मङ्गलकरण महागणपते मङ्गलकरण महागणपते मङ्गलकरण महागणपते
ಮಂಗಳಕರಣ ಮಹಾಗಣಪತಿ ಮಂಗಳಕರಣ ಆಸಂಗವದನ ಆನಂದ ಸದನ ಆಸಂಗವದನ ಆನಂದ ಸದನ ಮಹಾದೇವ ಶಿವ ಶಂಭೋ ನಂದನ ಆಸಂಗವದನ ಆನಂದ ಸದನ
जय जय साई चंद्रशेखरा शंकरा सदा शिवा चंद्रशेखरा शंकरा सदा शिवा चंद्रशेखरा शंकरा सदा शिवा चंद्रशेखरा चंद्रशेखरा साई शंकरा चंद्रशेखरा साई शंकरा नीलकंठ शूलधारी साई शंकरा नीलकंठ शूलधारी साई शंकरा नेत्र त्रिपुरहारी साई शंकरा चंद्रशेखरा साई शंकरा चंद्रशेखरा साई शंकरा चंद्रशेखरा सत्य साई शंकरा शंकरा सदा शिवा चंद्रशेखरा चंद्रशेखरा साई शंकरा नीलकंठ शूलधारी साई शंकरा बालनेत्र त्रिपुरहारी साई शंकरा चंद्रशेखरा सत्य साई शंकरा रघुवीरं गणधीरं रघुवीरं गणधीरं राम राम जय जय राम रघुवीरं गणधीरं
चरण पतित जनावन पावन चरण पतित जनावन पावन चरण पतित जनावन नारायण हरि नम भजोरे नारायण हरि नम भजोरे नारायण वेद पारायण करुणा भरण भवभय हरण पावन चरण पतित जनावन नारायण हरि नारायण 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 नारायण हरि नारायण
నారాయణ గోవింద మాధవ సాయి నారాయణ గోవింద నారాయణ గోవింద మాధవ సాయి నారాయణ గోవింద కేశవ నారాయణ గోవింద మాధవ సాయి నారాయణ గోవింద కేశవ సత్యనారాయణ గోవింద మాధవ సాయి నారాయణ గోవింద కేశవ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 రామ హరే రామ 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 హరే హరే సత్యనారాయణ గోవింద మాధవ సాయి నారాయణ గోవింద కేశవ సత్యనారాయణ గోవింద మాధవ సాయి నారాయణ గోవింద కేశవ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 రామ హరే రామ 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 హరే హరే నారాయణ గోవింద మాధవ సాయి నారాయణ గోవింద కేశవ శాంతి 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 సమస్త లోకా సుఖినో భవంతు సమస్త లోకా సుఖినో భవంతు సమస్త లోకా సుఖినో భవంతు शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की